ओम श्री महागणाधिपते नमः। श्री गुरुभ्यो नमः। श्री मात्रे नमः। श्री गणेशावतार स्तोत्रम्। ई गणेशावतार स्तोत्रम् मुद्गल पुराणमुलंदी। प्रथम पूजल्लो अंदुकोने श्री गणेशुण्णि प्रार्थिस्ते मन कोरिकलन्नी तीरुतायनि मनंदरिकी तेलिसिन विषयमे। ई स्वामीवारी अवतार स्तोत्रान्नि नित्यं भक्तितो पठिंचिन लेदा विन्न सत्संतानं कलुगुतुंदी। दुःखालु दूरमवुतायि। ధనధాన్యాలు సమృద్ధిగా లభిస్తాయి। ధర్మార్థ కామ మోక్షన సాధనం కూడా ఈ స్తోత్రమేని పెద్దలు చెప్తున్నారు। శుభవస్తు। మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్లయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి। నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను। వాటిని విని భగవంతుని కృపకు పాత్రలుగండి। వివిధ రకాల ప్రయోజనాలను పొందండి। థాంక్యూ। శ్రీ గణేష్ అవతార స్తోత్రం। अंगिरस उवाच अनंता अवतारश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सुरासुरहन्तास सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्तास आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः सविज्ञेय सांख्येभ्य सिद्धिदायकः लोभासुर प्रहर्ता च मूषकगः प्रकीर्तितः लंबोदरावतारो वै क्रोधासुर निबर्हणः आखुगः शक्ति ब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुर प्रदाहकः मयूरवाहनश्चायं स्वौरमात्मधर स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुर प्रहंता सा विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च अभिमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एते अष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः एषां भजनमात्रेण स्वस्व ब्रह्म प्रधारकाः स्वानन्दवासकारी सा गणेशानः प्रकथ्यते स्वानन्दे योगी विदृष्टो ब्रह्मणि नात्र संशयः तस्यावतार रूपाश्चाष्टौ विघ्नहरणाः स्मृताः स्वानन्द भजनेनैव लीलास्तत्र भवन्ति हि माया तत्र स्वयं लीना भविष्यति सुपुत्रका संयोगे मौन भावश्च समाधि प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिध्यति माया भेदमयं ब्रह्मा निर्वृत्ति प्राप्यते परा योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैकृता नाना शांति प्रमोदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शांति रूपा सा योग शांति प्रकीर्तिता योगस्य योगता दृष्टा सर्व ब्रह्म सुपुत्रका न योगात् परमं ब्रह्मा ब्रह्मभूतेन लभ्यते एतदेव परम गुह्यं कथितं वत्सते लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रं इदं शोकविनाशनं धनधान्य समृद्ध्यादिप्रदं भाविन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मनायकं भक्तिदृढकरं चैव भविष्यति न संशयः इति श्रीमुद्गलपुराणे गणेशावतारस्तोत्रं सम्पूर्णम्। सर्वं श्रीकृष्णार्पणम्।